नमो आंजनेयम् नमो दिव्यकायम् नमो वायुपुत्रम् नमो सूर्यमित्रम् नमो निखिल रक्षाकरम् रुद्र रूपम् नमो मारुतिम् कामदूतम् नमामि नमो वानरेशम् नमो दिव्यभासम् नमो वज्रदेहम् नमो ब्रह्मतेजम् गुरुर्ब्रह्मा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्विष्णुः गुरुर्देवो गुरुर्देवो महेश्वरः महेश्वरः गुरुस्साक्षात् गुरुस्साक्षात् परं ब्रह्म परं ब्रह्म तस्मै तस्मै गुरवे नमः श्री गुरवे नमः श्रीवेङ्कटाचलाधीशम् श्रीवेङ्कटाचलाधीशम् श्रियाध्यासि वक्षसम् श्रियाध्यासितवक्षसम् श्रुतचेतनमन्दारम् श्रुतचेतनमन्दारम् श्रीनिवासमहं भजे श्रीनिवासमहं भजे अथसंकल्पः अथसंकल्पः श्रीमतु श्रीमतु आदिवराहक्षेत्रे आदिवराहक्षेत्रे विराजमानस्य विराजमानस्य अखिलाण्डकोटि अखिलाण्डकोटि ब्रह्माण्डनायकस्य ब्रह्माण्डनायकस्य पद्मावती जाने पद्मावती जाने भगवतः भगवतः वेङ्कटेश्वर स्वामिनः वेङ्कटेश्वर स्वामिनः सन्निधौ सन्निधौ धर्म विग्रहस्य धर्म विग्रहस्य श्रीरामचन्द्र प्रभो श्रीरामचन्द्र प्रभो बालसेवकस्य बालसेवकस्य हनुमतः प्रसादेन प्रसादेन अस्मिन् अस्मिन् भुवने भुवने विसूचिका विसूचिका कृमिजनिता कृमिजनिता समस्ता समस्ता दुष्प्रभाव दुष्प्रभाव निर्मूलन निर्मूलन द्वारा द्वारा सर्वेषां सर्वेषां आस्तिक महाजनानां आस्तिक महाजनानां सर्वविध सर्वविध स्थिरता सुस्थिरता सिद्ध्यर्थम् सिद्ध्यर्थम् विद्या विद्या वित्त वित्त व्यापार व्यापार देश देश रक्षणादि रक्षणादि रंगेषु रंगेषु सर्वतोमुख सर्वतोमुख अभिवृद्धि अभिवृद्धि द्वारा द्वारा श्रीरामराज्यस्य श्रीरामराज्यस्य पुनः पुनः व्यवस्थापनार्थम् व्यवस्थापनार्थम् सद्भावानां सद्भावानां सत्संकल्पानां सत्संकल्पानां सत्कार्याणाञ्च सत्कार्याणाञ्च सर्वतोमुख सर्वतोमुख विजय विजय सिद्ध्यर्थम् सिद्ध्यर्थम् भारतवर्षस्य भारतवर्षस्य अभिवृद्धौ अभिवृद्धौ निमग्नानां निमग्नानां अधिकारिणां अधिकारिणां सैनिकानां सैनिकानां कर्षकवणिगादीनां कर्षकवणिगादीनां उपाध्याय उपाध्याय वैज्ञानिक वैज्ञानिक वैद्यादीनाञ्च वैद्यादीनाञ्च सर्वेषां सर्वेषां कुटुम्बानां कुटुम्बानां आयुरारोग्य आयुरारोग्य ऐश्वर्य ऐश्वर्य सद्बुद्धि इत्यादि सद्बुद्धि इत्यादि सर्वशुभफल सर्वशुभफल प्राप्त्यर्थम् प्राप्त्यर्थम् श्रीरामचन्द्र श्रीरामचन्द्र रूपान्तरस्य रूपान्तरस्य श्रीमतु श्रीमतु वेङ्कटेश्वर वेङ्कटेश्वर परब्रह्मणः परब्रह्मणः श्रीमतु श्रीमतु आञ्जनेयस्य च आञ्जनेयस्य च परिपूर्ण परिपूर्ण अनुग्रह अनुग्रह सिद्ध्यर्थम् सिद्ध्यर्थम् श्रीमतु श्रीमतु वाल्मीकि वाल्मीकि रामायण रामायण अन्तर्गते अन्तर्गते सुन्दरकाण्डे सुन्दरकाण्डे यथाशक्ति यथाशक्ति पञ्चदश सर्ग पञ्चदश सर्ग
సర్గ శ్లోకపారాయణం శ్లోకపారాయణం శ్రీ శ్రీ ధన్వంతరి ధన్వంతరి మంత్రపారాయణం మంత్రపారాయణం తథా తథా శ్రీ శ్రీ శివరామాష్టక శివరామాష్టక పారాయణం చ పారాయణం చ అన్యోన్య అన్యోన్య సాహాయ్యేన సాహాయ్యేన ఆచార్య ముఖేన ఆచార్య ముఖేన కరిష్యామహే కరిష్యామహే శ్రీరామ ప్రార్థన శ్రీరామ ప్రార్థన రామాయ రామాయ రామ భద్రాయ రామ భద్రాయ రామచంద్రాయ రామచంద్రాయ వేధసే వేధసే రఘునాథాయ రఘునాథాయ నాథాయ నాథాయ సీతాయ సీతాయ హరయే నమః హరయే నమః శ్రీ ఆంజనేయ ప్రార్థన శ్రీ ఆంజనేయ ప్రార్థన గోష్పదీకృత గోష్పదీకృత వారాసిం వారాసిం మశకీకృత మశకీకృత రాక్షసం రాక్షసం రామాయణ రామాయణ మహామాలా మహామాలా రత్నం వందే రత్నం వందే అనిలాత్మజం అనిలాత్మజం శ్రీ వాల్మీకి ప్రార్థన శ్రీ వాల్మీకి ప్రార్థన పూజంతం పూజంతం రామ రామేతి రామ రామేతి మధురం మధురం మధురాక్షరం మధురాక్షరం ఆరుహ్య ఆరుహ్య కవితాశాఖం కవితాశాఖం వందే వందే వాల్మీకి కోకిలం వాల్మీకి కోకిలం శ్రీ హనుమతే నమః శ్రీ హనుమతే నమః అథ అథ సుందరకాండే సుందరకాండే పంచదశ సర్గః పంచదశ సర్గః నిశ్వాస బహుళాం నిశ్వాస బహుళాం భీరుం భీరుం భుజగేంద్ర భుజగేంద్ర వధూమివ వధూమివ శోకజాలేన శోకజాలేన మహతా మహతా వితతేన వితతేన నరాజతీం నరాజతీం నిశ్వాస బహుళాం నిశ్వాస బహుళాం భీరుం భీరుం భుజగేంద్ర భుజగేంద్ర వధూమివ వధూమివ శోకజాలేన శోకజాలేన మహతా ధూమజాలేన ధూమజాలేన శిఖామివ శిఖామివ విభావసో తాం స్మృతిమివ స్మృతిమివ సందిగ్ధాం రుద్ధిం నిపతితామివ నిపతితామివ సంసక్తాం ధూమజాలేన ధూమజాలేన శిఖామివ శిఖామివ విభావసో విభావసో తాం స్మృతిమివ స్మృతిమివ సందిగ్ధాం సందిగ్ధాం రుద్ధిం రుద్ధిం నిపతితామివ నిపతితామివ విహతామివ చ విహతామివ చ శ్రద్ధాం శ్రద్ధా ఆశాం ఆశా ప్రతిహతామివ ప్రతిహతామివ సోపసర్గాం సోపసర్గాం యథా సిద్ధిం యథా సిద్ధిం బుద్ధిం సకలుషామివ సకలుషామివ విహతామివ చ విహతామివ చ శ్రద్ధాం శ్రద్ధా ఆశాం ఆశా ప్రతిహతామివ ప్రతిహతామివ సోపసర్గాం సోపసర్గాం యథా సిద్ధిం యథా సిద్ధిం బుద్ధిం బుద్ధిం సకలుషామివ సకలుషామివ అభూతేన అభూతేన అపవాదేన అపవాదేన కీర్తిం కీర్తిం నిపతితామివ నిపతితామివ రామోపరోధ రామోపరోధ వ్యథితాం వ్యథితాం రక్షోహరణ రక్షోహరణ కర్షితాం కర్షితాం అభూతేన అభూతేన అపవాదేన అపవాదేన కీర్తిం కీర్తిం నిపతితామివ నిపతితామివ రామోపరోధ
रामो परोध व्यथिताम् रक्षो हरण कर्षिताम् अबलाम् मृगस्याबाक्षीम् वीक्षमानाम् ततस्ततः बाष्पाम्बु परिपूर्णेन कृष्णवक्राक्षि पक्ष्मणा वदनेन अप्रसन्नेन निश्वसन्तीम् पुनः पुनः अबलाम् मृगशाबाक्षीम् वीक्षमाणाम् ततस्ततः बाष्पाम्बु परिपूर्णेन कृष्णवक्राक्षि पक्ष्मणा वदनेन अप्रसन्नेन निश्वसन्तीम् पुनः पुनः मलपङ्कधराम् दीनाम् मण्डनार्हाम् अमण्डिताम् प्रभाम् नक्षत्रराजस्य कालमेघैरिव आवृताम् मलपङ्कधराम् दीनाम् मण्डनार्हाम् अमण्डिताम् प्रभाम् नक्षत्रराजस्य कालमेघैरिव आवृताम् तस्य सन्दिदिः बुद्धिः मुहुस्सीताम् निरीक्ष्यतु आम्नायानाम् अयोगेन विद्याम् प्रशिथिलामिव तस्य सन्दिदिः बुद्धिः मुहुस्सीताम् निरीक्ष्यतु आम्नायानाम् अयोगेन विद्याम् प्रशिथिलामिव दुःखेन बुभुधे सीताम् हनुमाननलङ्कृताम् संस्कारेण यथाहीनाम् वाचम् अर्थान्तरङ्गताम् दुःखेन बुभुधे सीताम् हनुमाननलङ्कृताम् संस्कारेण यथाहीनाम् वाचम् अर्थान्तरङ्गताम् श्लोकश्वासबहुलाम् भीरुम् भुजगेन्द्र वधूमिव शोकजालेन महता विततेन नराजतीम् संसक्ताम् भूमजालेन शिखामिव विभावसोः ताम् स्मृतिमिव सन्दिग्धाम् रुद्धिम् निपतितामिव विहतामिव च श्रद्धाम् आशाम् प्रतिहतामिव सोपसर्गाम् यथा सिद्धिम् बुद्धिम् सकलुषामिव अभूतेन अपवादेन कीर्तिम् निपतितामिव
रामो परोध व्यथिताम् रक्षो हरण कर्षिताम् अबलाम् मृगशाबाक्षीम् वीक्षमाणाम् ततस्ततः परिपूर्णेन कृष्णवक्राक्षि पक्ष्मणा वदनेन अप्रसन्नेन निश्वसन्ति पुनः पुनः मलपङ्कधराम् दीनाम् मण्डनार्हाम् अमण्डिताम् प्रभाम् नक्षत्रराजस्य कालमेघैरिव आवृताम् तस्य सन्दिदिहे बुद्धिः मुहुः सीताम् निरीक्ष्यतु आम्नायानाम् अयोगेन विद्याम् प्रशिथिलामिव दुःखेन बुधे सीताम् हनुमाननलङ्कृताम् संस्कारेण यथाहीनाम् वाचम् अर्थान्तरङ्गताम् इति सुन्दरकाण्डे पञ्चदश सर्गे नव श्लोकाः श्रीरामस्तुतिः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् श्रीरामम् भूयो भूयो नमाम्यहम् फलश्रुतिः बुद्धिर्बलं यशोधैर्यम् निर्भयत्वमरोगिता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् श्रीहनुमते नमः अथ धन्वन्तरि ध्यानम् अच्युतानन्त गोविन्द विष्णोनारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे आरोग्यं दीर्घमायुष्यम् बलं तेजोधियं श्रियं स्वभक्तेभ्यः अनुगृह्णन्तम् वन्दे धन्वन्तरिं हरिं धन्वन्तरेरिमं श्लोकम् भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय महाविष्णवे स्वाहा वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात् अथ
श्री शिवरामाष्टकम् शिवहरे शिवहरे शिवरामसखे शिवरामसखे प्रभो प्रभो त्रिविधताप त्रिविधताप निवारण निवारण हे विभो अज जनेश्वर जनेश्वर यादव यादव पाहि माम शिवहरे शिवहरे विजयं कुरु मे वरम कमललोचन कमललोचन रामदयानिधे रामदयानिधे हर गुरु गजरक्षक गजरक्षक गोपते गोपते शिवतनो शिवतनो भवशंकर भवशंकर पाहि माम शिवहरे शिवहरे विजयं कुरु मे वरम सुजनरंजन मंगलमंदिरम भजन्ति ते पुरुषाः परमं पदं भवति तस्य सुखं परमाद्भुतं शिवहरे विजयं कुरु मे वरम जय युधिष्ठिरवल्लभ भूपते जय जयार्जित पुण्य पयोनिधे जय कृपामय कृष्ण नमोस्तुते शिवहरे विजयं कुरु मे वरम भव विमोचन माधव मापते सुखविमानस हंस शिवारते जनकजारत राघव रक्षमां शिवहरे विजयं कुरु मे वरम अवनिमंडल मंगल मापते जलदसुंदर राम रमापते निगम कीर्ति गुणार्णव गोपते शिवहरे विजयं कुरु मे वरम पतितपावन नाममयी लता तव यशो विमलम् परिगीयते तदपि माधव माम् किम् उपेक्षसे शिवहरे विजयं कुरु मे वरम् असुरतापक देवरमापते विजयदः तव नाम धनोपमे मयि कथं करुणार्णव जायते शिवहरे विजयं कुरु मे वरम् हनुमतः प्रियचापकर प्रभो सुरसरितु धृतशेखर हे गुरो मम विभो किमु विस्मरणं कृतं शिवहरे विजयं कुरु मे वरम् आहा जनरंजन सुंदरं
सुंदरम पठति पठति यः यः शिवराम शिवराम कृतस्तवम कृतस्तवम विशति विशति राम रमा राम रमा शरणाम्बुजे शरणाम्बुजे शिवहरे शिवहरे विजयं कुरु विजयं कुरु मे वरम मे वरम प्रातरुत्थाय प्रातरुत्थाय यो भक्त्या यो भक्त्या पठेतु एकाग्रमानसः एकाग्रमानसः विजयो विजयो जायते तस्य जायते तस्य विष्णुमाराध्यम् विष्णुमाराध्यम् आप्नुयात् आप्नुयात् इति यदि श्री श्री शिवरामाष्टकम् शिवरामाष्टकम् समस्त विजयములను చేకూర్చేటటువంటి శివరామ ఆరోగ్యం పద్మబంధు ఆరోగ్య పద్మబంధు నితరతు నితరా నితరతు నితరా సంపదం సీతరస్మిహి సంపదం సీతరస్మిహి భూలాభం భూమిపుత్రః భూలాభం భూమిపుత్రః సకల గుణయుతా సకల గుణయుతా వాగ్విభూతించ సౌమ్యః వాగ్విభూతించ సౌమ్యః సౌభాగ్యం దేవమంత్రి సౌభాగ్య देवमंत्री विपुभयशमनम् विपुभयशमनम् भार्गवशौर्यमार्गिहि भार्गवशौर्यमार्गिहि दीर्घायुस्सैंहिकेयः दीर्घायुस्सैंहिकेयः विपुलतरयशः विपुलतरयशः केतुराचन्द्रतारम् केतुराचन्द्रतारम् अरिष्टानि प्रणश्यन्तु अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च दुरितानि भयानि च शान्तिरस्तु शुभम् मेस्तु शान्तिरस्तु शुभम् मेस्तु ग्रहाः कुर्वन्तु मङ्गलम् ग्रहाः कुर्वन्तु मङ्गलम् अथ क्षमा प्रार्थना अथ क्षमा प्रार्थना यदक्षरपदभ्रष्टम् यदक्षरपदभ्रष्टम् मात्राहीनम् च यद् भवेत् मात्राहीनम् च यद् भवेत् तत्सर्वम् क्षम्यताम् देवा तत्सर्वम् क्षम्यताम् देवा नारायण नमोऽस्तु ते नारायण नमोऽस्तु ते अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा अध्यात्मना वा प्रकृते स्वभावात् अध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि अथ मङ्गलम् कल्याणनिधये निधयेर्थिनाम् श्रीवेङ्कटनिवासाय श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीनिवासाय मङ्गलम् नमो आञ्जनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रम् नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम्